काष्ठादग्निर्जायते मथ्यमानात् अग्निस्तोयं खन्यमाना ददाति। सोत्साहानां नास्ति साध्यं नराणां मार्गारब्धाः सर्वयत्नाः फलन्ति। सोत्साहकेभ्यः कार्यसाधकेभ्यः प्रियदर्शकेभ्यः स्वागतं व्याहरामो वयं। पुनरेकवारं भवतां समेषां हृदयाह्लादकरीम् इमां वार्तावलीं प्रस्तोतुं वार्तावलीगणः संसिद्धः। अहमस्मि मुकुलद्विवेदी। अयमहं नीतीश भारद्वाजः। सद्यस्तनीया वार्तावली कोरोना संक्रमणं धूलिसात् कर्तुं सततं कार्यसाधकानां भागीरथ कर्मपरं वृत्तान्तं संस्कृत गुरुकुलीय यात्रां च प्रस्तौति। प्रस्तूयते छात्र प्रतिष्ठित कुलपतेः ज्ञानवर्धकः अभिनव साक्षात्कारः। यथा मृगाः मृगैः संगमुपव्रजन्ति गावश्च गोभिः तथैव ज्ञानवर्धिका इयं वार्तावली सुभाषितं प्रति व्रजति। वाचां शौचं च मनसः शौचमिन्द्रियनिग्रहः सर्वभूतदया शौचमिहितच्छौचं परार्थिनाम्। वाणी की पवित्रता, मन की पवित्रता, इंद्रिय निग्रह तथा सभी जीवित प्राणियों के प्रति दया की भावना का होना, ये सभी गुण मानव में दूसरों की भलाई के लिए ही होते हैं। In the social life, a knowledgeable and learned person is praised and venerated everywhere. Through the acquired skill and knowledge, all types of things can be obtained, and for this very reason, knowledge and learning are venerated everywhere. यदा वैश्विक जगति सर्वत्र संक्रमण प्रकोपः प्रसृतः अस्ति तदा सुभाषितपराणि वचनानि अस्मभ्यम् आशां जनयन्ति प्रेरयन्ति च। सत्यं वार्तावली अपि वैश्विक घटनापरं प्रवाहि वार्तावृत्तं प्रति प्रेरयति अस्मान्। जानीमस्तावत् वैश्विक घटनाक्रमं प्रवाहि वार्ता माध्यमेन। प्रधानमन्त्रिणा नरेन्द्रमोदिना दृश्यश्रव्य परान्तर्जालीय माध्यमेन एतद्वर्षीयः 16 प्रवासी भारतीय दिवसः समारब्धः। अवसरेऽस्मिन् तेन प्रत्यपादि यत् समाह्वानयुते गतवर्षे अधिविश्वं वैश्विक भारतीय समुदायेन यादृशः प्रयासो विहितः तद्धि भारताय गौरवास्पदमस्ति। 63 संख्याकानां राज्य केन्द्रशासित प्रदेशानां 26,700 जनपदेषु कोविड-19 इति वैश्विक संक्रमण प्रतिरोधी सूच्यौषधस्य सीमित परीक्षणाभ्यासः समारब्धः। केन्द्रीय स्वास्थ्य मंत्रिणा डॉक्टर हर्षवर्धनेन चेन्नईस्थ शासकीय चिकित्सालये अनुष्ठीयमाणः परीक्षणाभ्यासः निरीक्षितः। तेन प्रोक्तम् अल्पसमये भारतेन सूच्यौषधम् अस्ति विकसितम्। भारतीय प्रौद्योगिक संस्थानेषु प्रवेशाय ऐषमो मुख्य अभियान्त्रिकीय कनिष्ठ प्रवेश परीक्षा आगामी जुलाई मासस्य 3 दिनाङ्के समायोक्ष्यते। केन्द्रीय शिक्षा मंत्री डॉक्टर रमेश पोखरियालो निशंको अवादीत् यत् एतत् संस्थानेषु प्रवेशाय 12.25% अंकानाम् अनिवार्यता अर्हता अस्ति अपसारिता। नैकेषु स्थलेषु बर्ड फ्लू इति पक्षी ज्वर संक्रमणम् अपाकर्तुं केन्द्रीय स्वास्थ्य मंत्रिणा बहुविषयिणी समितिरेका अस्ति संघटिता। एकम् उच्चस्तरीयं दलं केरलराज्ये अस्ति कार्यरतं। H5N1 एवियन इन्फ्लुएंजा इति संक्रमण रोगं समाश्रित्य केन्द्रीय पर्यावरण मन्त्रालयेन एतत् अवरोद्धुं परामर्शोऽस्ति प्रख्यापितः। अस्य शताब्दस्य 20-21-वर्षाय शारदीय विपणन सत्रे धान्यक्रयणम् उन्नतमानाङ्कस्तरं यावत् समधिगच्छत्। प्रायः 68 लाख कृषकेभ्यो 90,000,400 कोटि रूप्यकात्मको न्यूनतम समर्थनपरो लाभः। श्रीलंका देशस्य यात्रारतः विदेश व्यवहार मंत्री डॉक्टर सुब्रह्मण्यम जयशंकरः तत्रत्य राष्ट्रपतिना गोतबाया राजपक्षे इत्येनम् अपि च स्वीयं समकक्षं दिनेश गुणावर्धने इत्येनं च अमिलत्। कोविड-19 संक्रमणं समेत्य सामुद्रिक विषयेषु परस्पर हित संवर्धनार्थं समाह्वानानि च सम्मुखीकर्तुं विहिता चर्चा।
संयुक्तराज्यामेरिकीयेन संसदा निर्वाचकमण्डलीय परिणामो अस्ति अनुमोदितः। जो बाइडेन अमेरिकायाः राष्ट्रपतिरूपेण आगामि 20 दिनाङ्के शपथवचनेन प्रतिज्ञापयिष्यते। ध्येयमस्ति यत् बाइडेन इत्यनेन 6,300 मतानि अधिगतानि, अपरतः डोनाल्ड ट्रम्प इत्यनेन 32,200 मतान्येव सन्ति प्राप्तानि। राष्ट्रपतिपदाय अमेरिकीय संसदः अन्तिमस्वीकृतेः प्राक् तत्रत्य कैपिटल भवने ट्रम्प समर्थकैः समाचरिते हिंसघटनाक्रमे 4 जनाः मृताः। प्रधानमन्त्रिणं नरेन्द्रमोदिनं समेत्य विश्वस्य नैके नेतारः घटनाम् इमाम् आलक्ष्य दुःखं प्राकटयन्। चीनदेशे कोरोना इति वैश्विक संक्रमणोत्पत्तिपरम् अन्वेषणं विधातुम् अन्ताराष्ट्रिय विशेषज्ञानां दलाय अनुमतिः प्रत्याख्याते सति विश्व स्वास्थ्य संघटनेन चिन्ता प्रकाशिता। ध्येयमस्ति यत् कोरोनान्वीक्षणाय 10 सदस्यात्मकं दलं संस्थापितमासीत्। मुकुल, विश्वस्मिन्नपि विश्वे संक्रमणाकुलं सन् जनसमुदायम् इदानीं सूच्यौषधपरीक्षणाय उत्सहते। संक्रमणकालेऽस्मिन् महत् क्लेशम् अनुभूयते सर्वैः। नीतीश, गुणवन्तो जनाः प्रायेण क्लिश्यन्ते, निर्गुणास्तु सुखिनो भवन्ति। अस्माकीनाः गुणवन्तः वैज्ञानिकाः कोरोना संक्रमण प्रतिरोधि सूच्यौषधपरं गुणं साधितवन्तः। कोरोना इति वैश्विक संक्रमणं पराङ्मुखीकर्तुम् अशेषे हि देशे संक्रमण प्रतिरोधी सूच्यौषधस्य परीक्षणाभियानमस्ति प्रारब्धम्। एकस्मिन् कार्यक्रमे प्रधानमन्त्रिणा मोदिना भारते विनिर्मितं सूच्यौषधद्वयम् आसीत् सबलं प्रतिपादितम्। अमुना प्रत्यपादि यत् अनेन पदक्षेपेण देशेषु आत्मविश्वासोऽस्ति प्रादुर्भूतः। श्री मोदी अवोचत् यत् संक्रमणं विरुध्य भारतस्य अस्यै सफलतायै प्रत्येकं देशवासी गर्वम् अनुभवति। अधिभारतं कोरोना सूच्यौषध परीक्षणाभियानं प्रारब्धे सति स्वास्थ्यमन्त्रिणा डॉक्टर हर्षवर्धनेन प्रदेशीयैः स्वास्थ्यमन्त्रिभिः साकं दृश्य-श्रव्य परान्तर्जालीयोपवेशनं समाकारितम्। अमुना अवादि यत् प्रथमे चरणे निज चिकित्साकर्मिभ्यः प्रशासनाधीन चिकित्साकर्मिभ्यश्च आदौ सूच्यौषधं सुनिश्चीयते। ततोऽनन्तरम् आरक्षिकर्मिभ्यो, अर्धसैनिकेभ्यः, स्वास्थ्यकार्मिकेभ्यः इदं प्रदास्यते। अनन्तरं वयसा 50 जनेभ्यः इदं सौविध्यम् उपलब्धो भविता। ध्यानास्पदं तथ्यमिदं यत् देशे विनिर्मितं सूच्यौषधद्वयं स्वीकार्यताङ्गतम्। सूच्यौषध परीक्षणाय भिन्न भिन्न राज्येषु सीमित प्रयोगार्थम् अभियानं प्रवर्तितमस्ति। अस्य उद्देश्यं वर्तते यत् वास्तविक सूच्यौषध प्रयोगावसरे कीदृशमपि काठिन्यं नैव स्यात्। आगामि कतिपय दिवसेषु सूच्यौषध महाभियानं प्रारप्स्यते इत्याकल्यते। वार्तावली वृत्तं डीडी न्यूज़। अहो, वैज्ञानिकानां, चिकित्सकानां, स्वास्थ्यकर्मिणां, स्वच्छताकर्मिणां चेति कोरोना संक्रमण प्रतिरोधि वीराणां सामूहिक प्रयासाः फलान्विताः जायन्ते। प्रयासः अयं विनिर्दिशति, क्लेशः फलेन हि पुनर्नवतां विदत्ते। बन्धो, अल्पानामपि वस्तूनां संगतिः कार्यसाधिका भवति। अनेन न केवलं भारतम् अपितु अखिलमपि विश्वं लाभान्वितं भविता इत्येव आकल्यते। अस्मिन्नेव क्रमे अपरोपि बन्धुसंज्ञाम् अलङ्करोति एकः आचार्यः, यः हि चिरकालात् सम्पूर्ण विश्वं संस्कृत सम्भाषणेन एकसूत्रे अनुबध्नाति। प्रियदर्शकाः, अद्य वार्तावल्यां संवादार्थं विराजते श्री सोमनाथ संस्कृत विश्वविद्यालयस्य कुलपतिचरः श्रीमान् गोपबन्धु मिश्र महोदयः। वार्तावल्याः तृतीया प्रभागे साक्षात्काराय अद्य अस्माभिः सह विद्यन्ते श्री सोमनाथ संस्कृत विश्वविद्यालयस्य कुलपतिवर्याः श्रीमन्तः गोपबन्धु मिश्र महाभागाः। महोदय, वार्तावल्यां भवतां हार्दं स्वागतं, सादरं प्रणमामि।
महोदय, भवद्भिः तु विश्वस्मिन् विश्वे फ्रांस, जर्मन आदि नैकेषु देशेषु संस्कृत संभाषण वर्गाः समायोजिताः। तर्हि अत्र मे जिज्ञासा वर्तते यत् संस्कृत संभाषण शिक्षणस्य भवतां का पद्धति, पुनश्च विदेशेषु लोकानां संस्कृतं प्रति का दृष्टिः? मया अनुभूतं केवलम् अनुवादमुखेन विषयं ज्ञात्वा तेषां सन्तुष्टिः नास्ति। भाषायाः अधिकं महत्त्वम् अस्ति। मुखे भाषणं कर्तुं, संस्कृतभाषां श्रोतुं, किञ्च सुभाषितानि विज्ञातुं, विविधविषयान् साक्षात् विविधशब्दान् वाक्यानि च साक्षात् अवगन्तुं ते इच्छन्ति। अतः स्वतन्त्रतया मया तत्र सम्भाषणवर्गः सञ्चालितः। तत्र नैके जनाः आगताः ये साक्षात् संस्कृतस्य छात्राः न आसन्। ते कदाचित् तेषु चिकित्सकाः, इतरसेवायां निरताः, अवकाशम् आदाय अपि मम वर्गम् आगताः। तत्र मम शैली आसीत् साक्षात् शैली, व्याकरण अनुवादमुखेन न। तथा वयं पाठयामः, मम नाम गोपबन्धुः, भवतः नाम किं, यथा संस्कृतभारती द्वारा पाठ्यते तथैव साक्षात् शैल्या शब्दानां ज्ञानं, क्रमशः शब्दानां ज्ञानानन्तरम् अव्ययानां ज्ञानं, पुनः वर्तमानकालिकक्रियायाः प्रयोगः, गच्छति, लिखति, पठति, हसति, चलति, गच्छामि, लिखामि, पठामि, हसामि इति एतेन मुखेन साक्षात् शैल्या तत्र पाठितं बहु आनन्दः तेषां सञ्जातः। महोदय, अत्र च पुनरपि मे काचन अन्या जिज्ञासा वर्तते यत् इतरभाषाभ्यः संस्कृतानुवादः उत वा संस्कृतग्रन्थानाम् इतरभाषासु अनुवादप्रकरणे कीदृशाः दोषाः क्रियन्ते, तत् च अस्माभिः क्व ध्यानं देयम्? वस्तुतः संस्कृतभाषातः इतरभाषासु अनुवादः तु भवन्ति, भूयः भवन्ति स्म, इदानीमपि भवन्ति। अखिलभारतीयभाषासु पाठ्यपुस्तकानाम् इतरपुस्तकानामपि विविधभाषासु अनुवादाः तु प्रसरन्ति, किन्तु संस्कृतभाषायाम् इतरभाषातः अनुवादाः बहु न्यूनाः सन्ति। अनुवादद्वारा इतरभाषायां यानि साहित्यानि सन्ति, ये विषयाः सन्ति, तेषाम् अपि अवगमनं संस्कृत अध्येतॄणां कृते सुगमं भवति इति एतेन आशयेन एकः आशयः मया विज्ञातः आसीत् प्यारिस् नगरे। तेषाम् एकः प्रसङ्गः आसीत् यत् न केवलं स्वतन्त्ररचनाद्वारा, न केवलं प्राचीनसाहित्यपठनद्वारा, अपि तु अनुवादद्वारा विविधसाहित्यानाम् अनुवादमुखेन स्वभाषया तेषाम् आनयनेन अपि स्वसाहित्यस्य समृद्धिः भवति। तेन कारणेन इतरभाषायां रचिताः ग्रन्थाः तेषाम् अनुवादः संस्कृतभाषया भवति चेत् तर्हि अस्माकं संस्कृतसाहित्यमपि समृद्धिं गच्छति। महोदय, संस्कृते ईदृशः नैके अध्येतारः सन्ति ये संस्कृतव्याकरणस्य पारम्परिकरीत्या अध्ययनं न कृतवन्तः। तैः व्याकरणे नैके क्लेशाः अनुभूयन्ते। तादृशीणाम् अध्येतॄणां कृते कः उपायो भवेत्? पश्यतु भवान्, तत्र कापि भाषा भवतु नाम, न केवलं संस्कृतभाषा, इदानीम् अति परिचिततया आङ्ग्लभाषा स्वकीयभाषा आत्मीयभाषा इव प्रतीयते। तत्रापि बहु क्लेशः भवति तस्य अवगमने, वाक्यसंरचने, तत्सर्वं कर्ता क्रिया कर्म इति बोधे तथा तत्रापि क्लेशाः भवन्ति। अतः भाषाशिक्षणम् एषः प्रसङ्गः भिन्नः। विषय अवबोधः एषः प्रसङ्गः एकः विशिष्टः प्रसङ्गः। विषयबोधार्थं भाषा शिक्षणीया, किन्तु भाषा शिक्षणार्थं सर्वथा भाषा शिक्षणस्य कृते यादृशं कौशलम् अपेक्षते तादृशं सरलरीत्या साक्षात् रीत्या भाषायाः आदौ प्रथमसोपाने शिक्षणं करणीयम्। सामान्यतः ये जनाः तथा व्याकरणं न पठितवन्तः, किन्तु ते इतरां भाषाम् अपि व्यवहरन्ति। यथा एकः कश्चित् दक्षिणभारते विद्यमानः कश्चित् जनः, सः हिंदी भाषामपि पठति, जानाति, बङ्गभाषामपि पठति, रवीन्द्रठाकुरं पठितुम् इच्छति। स बङ्गभाषा पठनस्य विषये तादृशं कौशलं स्वीकरोति, तादृशं कौशलम् अस्माभिरपि एकां भाषां मत्वा, संस्कृतम् एका भाषा,
इतरभाषावत् एतस्याः भाषायाः अपि शिक्षणे सरलं कौशलम् अस्ति। सत्यं भणितं भवद्भिः। महोदय, संस्कृत विषयस्य पठन पाठनं विश्वविद्यालयेषु कया भाषया भवेत्? मम तु साक्षात् कथनं संस्कृत भाषया एव। एकं वाक्यं यदि एकं वाक्यम् उच्येत तर्हि तदेव। किन्तु स्वतन्त्रतायाः प्राक् यादृशी स्थितिः आसीत् आङ्ग्लजनानां कारणेन, तत् भवन्तः जानन्ति, सर्वे अपि जानन्ति। स्वतन्त्रतायाः अनन्तरम् अपि तादृशः प्रयोगः, तादृश विधानमपि न जातं, येन कारणेन संस्कृतं स्वमार्गेण विना सहायतां, विना अपरां भाषां, विना अपरस्याः भाषायाः सहायतां विना, यथा कापि भाषा, हिंदी भवतु, बंगभाषा भवतु, उत्कल भाषा भवतु, गुजराती भाषा भवतु, सर्वाः भाषाः स्वरीत्या स्वश्वासेन जीवन्ति। संस्कृतमेव केवलम् एका भाषा या अपरश्वासेन जीवितुम् अनुवादद्वारा इति तादृशी शैली विश्वविद्यालय पाठने, महाविद्यालय पाठने सर्वा एषा शैली प्रसृता। किन्तु क्रमशः पुनरपि संस्कृतं स्वश्वासेन जीवतु, स्वव्यवहारेण एव आत्मनः गौरवं प्रतिष्ठापयतु संसारे, यथा तस्य गौरवं, तस्याः गौरवम् अस्ति एव संस्कृतभाषायाः। ये अस्माकं कारणेन संस्कृतभाषायाः गौरवं पुनः आगमिष्यति इति न, तस्याः गौरवम् अस्ति एव। केवलं तस्याः यत् गौरवम् अस्ति, तदुपरि यत् मालिन्यं कथमपि अथवा व्यवहार अभाव कारणेन काचित् एषा भावना आगता, एषा कठिना, बहु केषाञ्चन कृते अस्ति, विदुषां कृते अस्ति, तादृशी भावना या समागता, तादृश भावनां निराकृत्य इदानीं तस्याः स्वजीवने श्वसनद्वारा जीवितुं शक्नोति, न केवलं जीवितुं, स्व आत्मनः गौरवं प्रकटयितुं शक्नोति इति तादृशः भावः उत्पादनीयः। अतः संस्कृतभाषया एव पाठनं पठनं च स्यात्। महोदय, अन्तिमे च संस्कृतस्य विकासदिशा भवतां का आगामी योजनाः सन्ति? कृपया अस्मान् बोधयन्तु। मम दृष्ट्या तु सर्वं किमपि शिक्षकाधीनं। यत् वर्तमानं, यत् भविष्यं, यत् अस्माभिः चर्च्यमानम् अस्ति, चिन्त्यमानम् अस्ति, आशास्यमानं च अस्ति, तत् सर्वं चित्रं शिक्षणाधीनं, शिक्षकाधीनं। शिक्षणकौशलं, शिक्षकस्य मनोजोगः, तादृशी वृत्तिः, शिष्याणां दोषः न, शिष्याः सिद्धाः। ते तत्र सामान्य मृत्तिकावत् भवन्ति, घटनिर्माणं शिक्षकैः करणीयम्। इदानीं शिक्षकाधीना व्यवस्था, शिक्षकाः तदर्थं सिद्धाः भवेयुः। व्यवहारे तादृश सत्यमेव उत्तमा भाषा अस्ति चेत्, यदि मुखे भाषणं नास्ति, भाषा कुत्र? भाषा भवेत्, भाषायाः प्रयोगः भवेत्, भाषा सरला अस्ति इति अवगमनम्, आत्मावगमनं भवेत्। इतरेषामपि यथा न्यायदर्शने भवति खलु, स्वार्थानुमानं परार्थानुमानं, स्वार्थावबोधः स्वावबोधः भवेत्। यत् संस्कृतं सरलं, परावगमनं भवेत्। नहीं कश्चित् वदति संस्कृतं कठिनं, न, एवं कठिनं नास्ति। तद् व्यवहारमुखेन, न केवलं भाषणमुखेन। संस्कृतं सरलम् अस्ति, बोधगम्यम् अस्ति, सर्वेषाम् अस्ति, जातिविशेषस्य नास्ति। ये केचन अपवादाः सन्ति, तान् निराकृत्य ते तत् सर्वं किमपि शिक्षकाधीनं। शिक्षकस्य शिक्षणकौशलं कीदृशं कौशलम् अस्ति, आगामी काले अथवा वर्तमानकाले अपि यः कोऽपि यस्मिन् स्तरे शिक्षकः भवतु, प्राथमिकस्तरे, माध्यमिकस्तरे, उच्चविद्यालयस्तरे, महाविद्यालयस्तरे, विश्वविद्यालयस्तरे, सर्वे संस्कृतशिक्षकाः येन केन रूपेण भवन्तु नाम, ते स्वस्वस्थाने स्वे कर्मण्यभिरतः संसिद्धिं लभते नरः। स्वस्वकर्मणि यदि एतया रीत्या संस्कृतं सर्वेषां भवेत्, संस्कृतं सर्वेषां कृते सरलं भवेत्, कोऽपि पठितुम् आगच्छेत् चेत् यदि सः पुनः निराशः भवति तर्हि मम दोषः, यदि तस्य मनसि उत्साहभङ्गः भवति तर्हि मम दोषः। मम अध्ययने, मम अध्यापने, मम अध्यापनकौशले, शिक्षणकौशले कोऽपि दोषः, तादृश दोषः निरसनीयः मया एव, न तु अपरेण।
महोदय, स्वीय व्यस्त जीवनचर्यातः किञ्चित् कालं निष्कास्य भवद्भिः अस्माभिः सह वार्ता विहिता, तदर्थं नैके धन्यवादाः। पुनश्च अस्माकं दर्शकानां मार्गदर्शनाय अपि भूयो भूयो धन्यवादाः। प्रणमामि। पाठयेम संस्कृतं जगति सर्वमानवान् इति धिया ज्ञानप्रसारकोऽयं कुलपतिवर्यः शतं ज्ञानकुलानि भुङ्क्ते इति मे मतम्। मुकुल, आबाल्यकालात् एतादृशाः जनाः भारतीय ज्ञानपरम्परां विवर्धयितुम् अनवरतं मनसा वाचा कर्मणा च तपांसि आचरन्ति। भारतीय ज्ञानपरम्परायाः आधारस्तम्भपराणि गुरुकुलानि तत्रत्य गुरवश्च निश्चप्रचमेव संस्मारणीयाः। कथं नहि, दिल्लीस्थ गुरुकुलीयं विवरणं प्रस्तोतुमेव अस्ति अस्माकम् अग्रिमः वृत्तविशेषः। बहु शोभनमिदं, सुन्दरे किन्न सुन्दरम्। दिल्ली उत वा इन्द्रप्रस्थं कस्य न विदितम् इदम् ऐतिहासिकं नगरम्। सहस्रेभ्यः अब्देभ्यः भारतस्य भाग्यम् अनेन ऐतिहासिकेन नगरेण एव निर्धारितम् अजायत। सनातन संस्कृतेः संस्कृतभाषायाश्च मूलं समाप्तिं न गतम्। किमधिकम् अस्य नगरस्य सांस्कृतिक दृढतायाः संस्कृतशास्त्र जागृति परायाः प्रतीकभूतं वर्तते पुराचीनायाः दिल्ली नगर्याः प्रसिद्धं दरियागंज इत्याख्यं क्षेत्रस्थितं शारदा देवी संस्कृत विद्यापीठम्। अस्य विद्यापीठस्य उद्घाटनं शृङ्गेरी शारदापीठाधीश्वरेण श्रीमता शङ्कराचार्येण कृतं। तदा अस्मिन् विद्यापीठे 13 छात्राः अध्ययनरताः आसन्। येन विद्यापीठेन विगत वर्षे एव प्राचीन गुरुकुल शिक्षा पद्धति प्रशिक्षण प्रचालनस्य स्वकीयायाः यात्रायाः सम्पूरितानि 25 वर्षाणि। गुरुकुल परम्परायाः जीवत् उदाहरणम् अत्रत्येषु वैदिक बटुकेषु सर्वथा सर्वदा च दृश्यते। ये खलु नित्यमेव त्रिकाल संध्योपासना पूर्वकं चतुर्णां वेदानां ऋचां गायत्री महामन्त्रस्य महामृत्युञ्जय मन्त्रस्य च पारायणं कुर्वन्ति। कनाडा देशे हिंदू टेम्पल ऑफ ऑटवा कार्ल्टन इत्यत्र भारतीय दर्शनस्य संस्कृत भाषायाः प्रशिक्षकः आचार्यः हिमांशु गौडः अपि शारदा देवी संस्कृत विद्यापीठस्य एव स्नातको वर्तते। मत्कृते शारदा देवी संस्कृत विद्यापीठात् संस्कृत भाषा अध्ययनं वरदानम् इव अवर्तत्। अद्य अहं केनडा देशे जनान् पौरोहित्यं संस्कृत भाषां च पाठयामि। शुक्ल यजुर्वेदीय माध्यम दिन शाखायाः संरक्षण परासौ वैदिक पाठशाला अद्वैत वेदान्तस्य संरक्षणस्य च विद्या केन्द्रं शारदा देवी संस्कृत विद्यापीठं विश्वभालभूतस्य भारत राष्ट्रस्य राजधान्यां दिल्ल्यां संस्कृत भाषायाः भारतीय संस्कृतेश्च गौरव पताकां दोदूयमानां विदधत् हर्ष प्रकर्ष पूर्वकं विगतेभ्यः 25 वर्षेभ्यो विराजते सर्वत्र। छायांकनकारेण जगपालेन सह अहं सुनील जोशी, डीडी न्यूज़, नवदिल्ली। अहो, एतद्वीक्ष्य दोलायते मे मनः। पक्षो अभविष्यतां चेत् सद्य एव उड्डीय गुरुकुलं गच्छेयम्। प्रियदर्शकाः, जानन्ति किल किमिच्छति अयं नीतीशः? गीतानुवादस्पर्धायै अभिनवं गीतं संस्मारयन्नस्ति। सत्यं, संस्मार्यते स्पर्धागीतमिदम्।
अस्य गीतस्य गेयतानुकूलमौलिकानुवादार्थं कालो वर्धते। प्रियदर्शकाः, राष्ट्रं कोरोना सूच्यौषधानुप्रयोगप्रक्रियाम् अनुपालयितुं वर्तते सन्नद्धम्। अचिरमेव कोरोना संक्रमणं पराङ्मुखी सन् अवसानं यास्यति। तावत्पर्यन्तं स्वस्थाः सुखिनश्च भवन्तु एतद्वचोभिः विरम्यते अस्माभिः। किन्तु तावत् अवधानता स्यात् यावन्न औषधं तावन्न शैथिल्यं। नमो नमः। अहं रुद्रेभिः वसुभिश्चराम्यहं मादित्यै उत विश्वदेवै अहं मित्रावरुणो भा बिभर्म्यहम् इन्द्राग्नि अहमश्विनो भा अहं सोममाहनसं बिभर्म्यहम् त्वष्टारमुतपूषणं भगम् अहं दधामि द्रविडं हविष्मते सुप्रावि यजमानय सुन्वते अहं राष्ट्री